सुब्रह्मण्यपञ्चरत्नस्तोत्रं षडाननं चन्दनलेपिताङ्गं महोरसं दिव्यमयूरवाहनम् रुद्रस्य सूनं सुरलोकनाथं ब्रह्मण्यदेवं शरणं प्रपद्ये जाज्वल्यमानं सुरवृन्दवन्द्यम् कुमारधारातटमन्दिरस्थं कन्दर्परूपं कमनीयगात्रं ब्रह्मण्यदेवं शरणं प्रपद्ये द्विषड्भुजं द्वादशदिव्यनेत्रं त्रयीतनुं शूलमसीददानं शेषावतारं कमनीयरूपम् ब्रह्मण्यदेवं शरणं प्रपद्ये सुरारिघोराहवशोभमानं सुरोत्तमं शक्तिधरं कुमारं सुधारशक्त्यायुधसो विहस्तं ब्रह्मण्यदेवं शरणं प्रपद्ये इष्टार्धसिद्धिप्रदमीशपुत्रम् इष्टान्नदं भूसुरकामधेनुं गङ्गोद्भवं सर्वजनानुकूलं ब्रह्मण्यदेवं शरणं प्रपद्ये यः श्लोकपञ्चमिदं पठतिह भक्त्या ब्रह्मण्यदेव विनिवेशितमानसास्सन् प्राप्नोति भोगमखिलं भुवि यद्यदिष्टम् అంతేసచ్చతి ముదా గుహ సామ్యమేవా సుబ్రహ్మణ్యస్వామి యొక్క ఈ ఐదు చరణాలను భక్తితో చదివిన వారు ఈ భూలోకంలో ఉన్నంత వరకు సకల భోగభాగ్యాలను అనుభవించి చివరికి స్వామిని చేరుకుంటారు